अथ श्री शनि भार्या स्तोत्रम्। यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्नेश्वरिः स्वयं मन्त्रं सर्वकामफलप्रदम्। क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभम् छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमो अर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय। स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने। यैभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मम कानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः। शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रन्तको यमः। सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरः कृता पीडा न भवति कदाचन। ध्वजननी धामनी चैव कंकाली कलहप्रिया। कलही कंटकी चापि अजा महिषी तुरंगमा। नामानि शनि भार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्नेश्वरिः स्वयं मन्त्रं सर्वकामफलप्रदम्। क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभम् छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमो अर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय। स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने। यैभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मम कानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः। शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रन्तको यमः। सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरः कृता पीडा न भवति कदाचन। ध्वजननी धामनी चैव कंकाली कलहप्रिया। कलही कंटकी चापि अजा महिषी तुरंगमा।
नामानि सनि भार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्नेश्वरिः स्वयं मन्त्रं सर्वकामफलप्रदम्। क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभम् छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमो अर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने यैभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम्। मम कानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रन्तको यमः। सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनि नामानि प्रातरुत्थाय यः पठेत् तस्य सौरः कृता पीडा न भवति कदाचन। ध्वजननी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापि अजामहिषी तुरंगमा। नामानि शनि भार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्नेश्वरिः स्वयं मन्त्रं सर्वकामफलप्रदम्। क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभम् छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमो अर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने यैभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम्। मम कानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रन्तको यमः। सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनि नामानि प्रातरुत्थाय यः पठेत् तस्य सौरः कृता पीडा न भवति कदाचन। ध्वजननी धामनी चैव कंकाली कलहप्रिया
कलही कंटकी चापि अजामहिषी तुरंगमा नामानि शनि भार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। यः पुरा राज्य भ्रष्टाय नलाय प्रददो किल स्वप्नेश्वरिः स्वयं मन्त्रं सर्वकामफलप्रदं क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम् नमो अर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने यैभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम् मम कानां भयं तस्य स्वप्नेष्वपि न जायते गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरः कृता पीडा न भवति कदाचन ध्वजननी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापि अजामहिषी तुरंगमा नामानि शनि भार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। यः पुरा राज्य भ्रष्टाय नलाय प्रददो किल स्वप्नेश्वरिः स्वयं मन्त्रं सर्वकामफलप्रदं क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम् नमो अर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने यैभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम् मम कानां भयं तस्य स्वप्नेष्वपि न जायते गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरः कृता पीडा न भवति कदाचन
ध्वजननी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापि अजामहिषी तुरंगमा नामानि शनि भार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। यः पुरा राज्य भ्रष्टाय नलाय प्रददो किल स्वप्नेश्वरिः स्वयं मन्त्रं सर्वकामफलप्रदं क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम् नमो अर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने यैभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम् मम कानां भयं तस्य स्वप्नेष्वपि न जायते गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरः कृता पीडा न भवति कदाचन ध्वजननी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापि अजामहिषी तुरंगमा नामानि शनि भार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। यः पुरा राज्य भ्रष्टाय नलाय प्रददो किल स्वप्नेश्वरिः स्वयं मन्त्रं सर्वकामफलप्रदं क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम् नमो अर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने यैभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम् मम कानां भयं तस्य स्वप्नेष्वपि न जायते गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः एतानि शनिनामानि प्रातरुत्थाय यः पठेत्
तस्य सौरः कृता पीडा न भवति कदाचन। ध्वजननी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापि अजामहिषी तुरंगमा। नामानि सनि भार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। यः पुरा राज्य भ्रष्टाय नलाय प्रददो किल स्वप्नेश्वरिः स्वयं मन्त्रं सर्वकामफलप्रदम्। क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभम् छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमो अर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय। स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने। यैभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम्। मम कानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रन्तको यमः। सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनि नामानि प्रातरुत्थाय यः पठेत् तस्य सौरः कृता पीडा न भवति कदाचन। ध्वजननी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापि अजामहिषी तुरंगमा। नामानि सनि भार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। यः पुरा राज्य भ्रष्टाय नलाय प्रददो किल स्वप्नेश्वरिः स्वयं मन्त्रं सर्वकामफलप्रदम्। क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभम् छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमो अर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय। स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने। यैभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम्। मम कानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रन्तको यमः। सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः।
एतानि शनि नामानि प्रातरुत्थाय यः पठेत् तस्य सौरः कृता पीडा न भवति कदाचन। ध्वजननी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापि अजामहिषी तुरंगमा। नामानि शनि भार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्नेश्वरिः स्वयं मन्त्रं सर्वकामफलप्रदम्। क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमो अर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय। स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने। यैर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मम कानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः। सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनि नामानि प्रातरुत्थाय यः पठेत् तस्य सौरः कृता पीडा न भवति कदाचन। ध्वजननी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापि अजामहिषी तुरंगमा। नामानि शनि भार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। इति श्री शनि भार्या स्तोत्रं सम्पूर्णम्।